गोदावर्या महानद्या उत्तरे सिंहपर्वते सुपुण्ये महुरपुरे सर्वतीर्थसमन्विते यज्ञेत्रेरणसूययां प्रदोषे बुधवासरे मार्गशीर्ष्यां महायोगी दत्तात्रेयो दिगम्बरः मालां कुण्डीं चडमरुं शूलं शङ्खं सुदर्शनं दधानं षड्भुजैस्मात्रा योगमार्गप्रवर्तकः भस्मोद्दूलितसर्वाङ्गो चटाजूटविराजितः रुद्राक्षभूषिततनुः साम्भवीमुद्रयायुतः भक्तानुग्रहकृन्नित्यं पापतापार्तिभञ्जनः बालोन्मत्तपिसा चाभः स्मतृगामी दयानिधिः यस्यास्ति मुहुरे निद्रा निवासः सिंहपर्वते प्रातः स्नानं च गङ्गायां ध्यानं गन्धर्वपत्तने कुरुक्षेत्रे चाचमनं धूतपापेश्वरे तथा विभूतिधारणं प्रातः सन्ध्याञ्च करहाटके कोलापुरेस्य भिक्षा च पाञ्चालेऽपि च भोजनं दिनगोविठ्ठलपुरे तुङ्गापानं दिने दिने पुराणश्रवणं यस्य नरनारायणाश्रमे विश्रामो शरदे सान्ध्यसन्ध्या पश्चिमासागरे कार्त्यवीर्यार्जुनायादोद्योगद्धिमुभयीं प्रभुः स्वात्मतत्त्वञ्च यदवे बहुगुरुप्राप्तमुत्तमम् आन्वी क्षिक्किमलर्काय प्रह्लादया तगीय चे धीमते आयुराजाय च वरान् साध्येभ्यो मोक्षसाधनं मन्त्रांश्च विष्णुदत्ताय सोमकान्ताय कर्म च स एवाविरभूद्भूयः पूर्णार्नवसमीपतः मासिसिते पक्षे चतुर्थ्यां राजविप्रतः सुमत्यां प्राक्सिन्धुतीरे रम्ये पीठापुरे वरे य आचार्यव्यवहृतिप्रायश्चित्तोपदे सकृत् निजाग्रजा बन्धपङ्गुविलोक्य प्रव्रजन् सुधीः मातापित्रोर्मुधे दृष्टिं गतिं ताभ्यामुपानयत् महीं प्रदक्षिणीकृत्य गोकर्णे त्र्यब्दमावसन् ततः कृष्णातटं प्राप्य मर्तुकामां सपुत्रकां निवर्त्य ब्राह्मणीं मन्दं प्रदोषं व्रतमादिशत् तत्पुत्रं विबुधं कृत्वा तस्याजन्मान्तरे प्रभुः पुत्रो भूत्वा नरहरिनामको काञ्चने नगरेऽप्यं वा मानयद्विपदो विभुः मासिपौषे सिते पक्षे द्वितीयायां शने जातमात्रो चोङ्कारं पपठाधापि मूकवत् सप्ताब्दान् लीलया स्थित्वा नानाकौतुककृत्प्रभुः उपनीतो पठ्यद्वेदान् सप्तमे वत्सरे स्वयम् आस्वास्य जननीं पुत्रद्वया दानेन बोधतः काशीं गत्वाङ्गयो भाग्यासि कृष्णसरस्वतीं कृत्वा गुरुं यतिर्भूत्वा वेदार्थान् सम्प्रकाश्य च लुप्तसन्न्यासि धर्मं च तेनेतुर्याश्रमं भुवि मेरुप्रदक्षिणीकृत्य शिष्यान् कृत्वा विभूरिसः पितृभ्यां दर्शनं दत्वा द्विजं स्थूलरुज्जार्दितं कृत्वा नामयमास्या सायन्देवं महामतिम् अब्धं स्थित्वा वैद्यनाथक्षेत्रे कृष्णातटे ततः भिल्लववाट्यान् चतुर्वासान् विभुर्गत्वा ततोग्रतः नृसिंहवाटिकाक्षेत्रे द्वादशाब्दान् वसन् सुधिः तत्र स्थित्वापि गन्धर्वपुरमेत्या वसन्मठे जीवयित्या मृतान् धृद्ध्वा महिषीं हरिं विश्वरूपं दर्शयित्वा ह्यतये विश्वनाटकः बर्वीरमानुशीलीलाः कृत्वा गुप्तोपि तत्र च य अस्ते भगवान् दत्तः सोऽस्मान् रक्षतु सर्वदा या सप्तविंशतिश्लोकैकृता कृता नक्षत्रमालिका तद्भक्तेभ्योऽर्पिता भक्ता भिन्न श्री दत्ततुष्टये द्वादश्यामाश्विने कृष्णो श्रीपादस्योत्सवो महान् माघे कृष्णे प्रतिपदि नरसिंहः प्रभोस्तदा इति श्रीवासुदेवानन्दसरस्वती विरचिता सम्पूर्णम्